ॐ श्रौत्रार्हन्ति जनैर्गुण्यैर्महर्षिभिर्हरतिमन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र अस्माभिः आदौ तावत् शून्य अभिषवे इति धातुः पठितः। अस्य स्नपनं, पीडनं, स्नानं, सुरासन्धानम् एते अर्थाः दृष्टाः। ततः स्वादिभ्यः धातुभ्यः कः विकरणप्रत्ययः इत्येतदर्थं सूत्रं तत्र पठितं। स्वादिभ्यः श्नुः। सुनोति, सुनुतः इत्यादीनि रूपाणि साधितानि। बहुवचने हुष्णुः सार्वधातुः इत्यनेन सुन्वन्तीति रूपाणि इति च रूपं साधितम्। अन्यानि अपि रूपाणि दृष्टानि। ततः लृटि तु विशेषः दृष्टः। सुनोतेः स्यसनोः इति। स्ये सनि च परे सुञः शो न स्यात्। नाम तत्र उपसर्गात् सुनोति सुखति इत्यादिना प्राप्तं यत् षत्वं तस्य निषेधार्थम् इदं सूत्रम् अस्माभिः दृष्टं। लृटि सनि च सनः उदाहरणचर्चा, सन्नन्त उदाहरणचर्चा व्याख्यायां विहिता। मूले तु तावत् विशोष्यति इति उदाहृतम्, अन्यथा विशोष्यति इति अनिष्टं रूपं भवति स्म। तदनन्तरं षिञ्बन्धने, शिञ निशाने, डुम्य प्रक्षेपणे, चिञ चयने इति एते धातवः पठिताः। ततः चिञ धातोः विषये वैकल्पिककुत्वविधायकं सूत्रं विभाषाचेः इति पठितम्। अभ्यासात् परस्य चिञः कुत्वं वा स्यात् सनि लिटि च इति अस्य सूत्रस्य अर्थः तत्र अस्माभिः दृष्टः। समीचीनम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। प्रणिचिनोतीति नेर्गदनद इति णत्वमिति भावः। विभाषाचेः चजोः कुघण्यतोः इत्यतः कुग्रहणमनुवर्तते। अभ्यासाच्च इत्यतः अभ्यासादिति संलिटोर्जेः इत्यतः संलिटोरिति च तदाह अभ्यासादित्यादिना इति एतावत्पर्यन्तः भागः व्याख्यायाः च पठितः। अयम् अस्माकं क्रमे तत्र प्रथमः पाठः स्वादिप्रकरणस्य प्रवृत्तः। अधुना तावत् तिङन्ते स्वादिप्रकरणस्यास्य द्वितीयः पाठः अस्माकं क्रमे आरब्धो भवति। अग्रे धातुः पठनीयः अस्ति स्तृञ आच्छादने इति। तत्र मूले परस्मैपदपक्षे आत्मनेपदपक्षे च एकैकं रूपं प्रदत्तं दृश्यते। तत्र लटि स्तृणोति इति कथयति, णत्वं भविष्यति अट्कुमाङ्गनम् इत्यादिना। व्याख्याता कथयति अनिट्। अस्तु, लटः रूपाणि वदामः। स्तृणोति, स्तृणुतः, स्तृण्वन्ति, स्तृणोषि, स्तृणुथः, स्तृणुधः, स्तृणोमि, स्तृणुवः, स्तृण्वः, स्तृणुमः, स्तृण्मः। आत्मनेपदपक्षे अपि रूपं मूले प्रदत्तमस्ति।
स्तृणुते कथं रूपाणि? स्तृणुते, स्तृण्वाते, स्तृण्वते, स्तृणुषे, स्तृण्वाथे, स्तृणुद्भे, स्तृण्वे, स्तृण्वहे, स्तृणुवहे, स्तृण्वहे, स्तृणुमहे, स्तृण्महे। एवं खलु? इति लटः रूपाणि कथयति। लिटि तस्तार अतुसाद लिटि तस्तार इति प्रयोगः भवति द्वित्वादिकं कृत्वा कथयति अतुसादौ ऋतश्च संयोगादेर्गुणः इति गुणः। एवं खलु? परन्तु तत्त्वसूत्रमग्रे पठिष्यते, एतावता न पठितमस्ति खलु। अतः लिङः चर्चा कृता अस्ति खलु स्तर्यात् इति, ततः अपि पूर्वम् इदं सूत्रं पठनीयं खलु इति मम भाति। स्तृणुते इत्यतः अपि पूर्वं क्षन्तव्यः गुणोर्ति नैव गुणोर्तिसंयोगा व्याख्याता किं कथयति अतुसादौ ऋतश्च संयोगादेर्गुणः। क्षन्तव्यः ऋतश्च संयोगादेः इति सप्तमाध्यायस्य द्वितीयं सूत्रं 3+40 सूत्रम् अत्र दृश्यमानमस्ति खलु। अस्तु, तर्हि तत्र केवलं सूत्रं ऋतश्च संयोगादेः इति भिन्नं सूत्रम् अस्माभिः पूर्वं पठितमिति इदानीं स्मर्यमाणम् अस्ति। सत्यं सूत्रद्वयमस्ति ऋतश्च संयोगादेर्गुणः, तत्तु पूर्वं पठितमस्ति अस्माभिः। ऋतश्च संयोगादेः इति सूत्रम् अधुना पठिष्यते। सम्यक् ऋतश्च संयोगादेर्गुणः इति सूत्रं किं कथयति? तत्र ह्वर इति धातुपठनवेलायाम् अयं पूर्वं पठितं वा हृष्यति हृ इति पठनवेलायां पूर्वं पठितं कौमुद्यां। ऋदन्तस्य संयोगादेः अङ्गस्य गुणः स्यात् लिटि इति उच्यते। अतः सत्यं सूत्रं पूर्वं पठितमस्ति, ममैव भ्रमः जातः आसीत्, अतः परिष्कुर्वन्तु। कथयति लिटितस्तार अतुसादौ ऋतश्च संयोगादेर्गुणः वृद्धिविषयेऽपि परत्वात् प्रवृत्तिः तस्तरतुः नैव सत्यं तस्तरतुः ततार तस्तरतुः तस्तरुः। कथयति ऋदन्तत्वात् थल्यपि नित्यं नेट्। एवं खलु? मध्यमपुरुष एकवचने तस्तरिता किं कथयति ऋदन्तत्वात् थल्यपि नित्यं नेट्, नाम नित्यतया नेट् न भवति सम्यक्। तर्हि तु तस्तरित इति न तस्तर्थ इति रूपं। द्विवचने तस्तरथुः तस्तर, उत्तमपुरुषे एकवचने तस्तार तस्तर उत्तमो वा तस्तरिव तस्तरिम इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षेऽपि रूपाणि व्याख्यात्र प्रदत्तानि सन्ति कानिचन। तस्तरे तस्तराते तस्तरिरे स्त्रिय आच्छादने अस्ति इति न विस्मर्तव्यं। सकर्मकः भवति अयं धातुः। मध्यमपुरुषे तस्तरिषे इति एकं रूपं ददाति। अग्रे तस्तराथे तस्तरिद्भे सम्यक्। उत्तमपुरुषे तस्तरे तस्तरिवहे तस्तरिमहे। ततः लोटि स्तर्ता स्तर्तारौ स्तर्तारः स्तर्तासि स्तर्तास्थः स्तर्तास्थः स्तर्तास्मि स्तर्तास्वः स्तर्तास्मः। ततः ऋत्थनोः स्ये इति कथयति। नैव आदौ आत्मनेपदपक्षेऽपि वक्तव्यानि खलु रूपाणि। लुटि स्तर्ता स्तर्तारौ स्तर्तारः स्तर्तासे स्तर्तासाथे स्तर्ताध्वे स्तर्ताहे स्तर्तास्वहे स्तर्तास्महे। लिटि कथयति ऋद्धनोः स्ये नाम इडागमः भवति स्तरिष्यति स्तरिष्यति स्तरिष्यतः स्तरिष्यन्ति स्तरिष्यसि स्तरिष्यथः स्तरिष्यथ स्तरिष्यामि स्तरिष्यावः स्तरिष्यामः इति आत्मनेपदपक्षे। ततः परस्मैपदपक्षे स्तरिष्यते स्तरिष्येते स्तरिष्यन्ते स्तरिष्यसे स्तरिष्येथे स्तरिष्यत्वे स्तरिष्ये स्तरिष्यावहे स्तरिष्यामहे। सम्यक्।
आम्। अग्रे कः लकारः? लोट् लकारः भवति परस्मैपदपक्षे। स्तृणोतु, स्तृणुतात्, स्तृणुतां, स्तृण्वन्तु, स्तृणु, स्तृणुतात्, स्तृणुतं, स्तृणुत, स्तृणवानि, स्त्रणवानि, स्तृणुवाव, स्तृणवाम। आत्मनेपदपक्षे स्तृणुतां, स्तृण्वातां, बहुवचने स्तृण्वतां, मध्यमपुरुषे स्तृणुष्व, स्तृण्वाथां, स्तृणुध्वं, स्तृणवै, स्तृणवावहै, स्तृणवावहमहै इति आत्मनेपदपक्षे रूपाणि भवन्ति। ततः अग्रे आम् लङ्लकारः भवति परस्मैपदपक्षे अस्तृणोत्, अस्तृणुताम्, अस्तृण्वन्, अस्तृणोः, अस्तृणुतम्, अस्तृणुत, अस्तृणवम्, अस्तृणुव, अस्तृण्व, अस्तृणुम, अस्तृण्म लोपश्चास्यान्नतृतीयामोः इति स्मर्तव्यम् अस्तु। आत्मनेपदपक्षे अस्तृणुत, अस्तृण्वाताम्, अस्तृण्वत, अस्तृणुथाः, अस्तृण्वाथाम्, अस्तृणुध्वम्, अस्तृण्वि, अस्तृणुवहि, अस्तृण्वहि, अस्तृण्महि, अस्तृण्महि लोपश्चास्यान्नतृतीयामोः। सम्यक्। विधिलिङ्गि व्याख्याता तु अन्यामेव चर्चां करोति। कथयति तत्र विधिलिङ्गि, आशीर्लिङ्गि परस्मैपदे इत्यादि कथयति व्याख्याता। भवतु नाम आदौ विधिलिङ्गः रूपाणि वदामः। तत्रापि परस्मैपदे आम् स्तृणुयात्, स्तृणुयातां, स्तृणुयुः, स्तृणुयाः, स्तृणुयातं, स्तृणुयात, स्तृणुयां, स्तृणुयाव, स्तृणुयाम। आत्मनेपदपक्षे स्तृण्वीत, स्तृण्वीयातां, स्तृण्वीरन्, स्तृण्वीथाः, स्तृण्वीयाथां, स्तृण्वीध्वं, स्तृण्वीय, स्तृण्वीवहि, स्तृण्वीमहि। समीचीनं। ततः परस्मैपदपक्षे तत्र आशीर्लिङ्गः परस्मैपदे तदेव व्याख्याता कृते। आशीर्लिङ्गे परस्मैपदे यासुटः कित्वात् गुणनिषेधे प्राप्ते आह गुणोर्तिसंयोगाद्योः इति गुणः एतेन गुणः भवति इति भावः। एवं खलु। तत्र कथं तर्हि रूपाणि? स्तर्यात् इति एकं रूपं दत्तमस्ति, अन्यानि रूपाणि कथनीयानि। स्तर्यात्, स्तर्यास्तां, स्तर्यासुः, स्तर्याः, स्तर्यास्तं, स्तर्यास्त, स्तर्यासं, स्तर्यास्व, स्तर्यास्म इति रूपाणि भवन्ति। सम्यक्। आत्मनेपदपक्षे तत्र विशेषः कश्चन पठ्यते। तदर्थं सूत्रमस्ति अग्रे। किम्? ऋतश्च संयोगादेः इति। तत्र ऋतः इति पञ्चम्यन्तं पदम्। एवं खलु। पञ्चमी विभक्तेः एकवचनं च इति अव्ययपदं भवति। संयोगादेः इति अपि पञ्चम्यन्तं पदं भवति। संयोगः आदिः यस्य सः संयोगादिः, तस्य संयोगादेः नैव पञ्चम्यन्तमेव तस्मात् संयोगादेः इति। लिङ्सिजावात्मनेपदेषु व्याख्याता किं कथयति? लिङ्सिजावात्मनेपदेषु इत्यनुवर्तते इट्सनिव इत्यतः इड्वेति। नाम इट्सनिव इति सूत्रात् इट् इति वा इति च अनुवर्तते इति भावः। तदाह ऋदन्तादित्यादिना सूत्रार्थः द्रष्टव्यः। एवं खलु। ऋदन्तात् संयोगादेः परयोः लिङ्सिचोः इड् वा स्यात् तङि। एवं खलु। नाम तत्र संयोगादिः धातुः अपेक्षितः। स्तृधातुः संयोगादिः वर्तते। ऋदन्तः च अपेक्षितः। अयं ऋदन्तोऽपि अस्ति। अथ परयोः लिङ्सिचोः नाम लिङ्गः सिचः च
इड् वा सदनविकल्पेन इडागमः भवति इति उच्यते। अतः स्तरिशीष्टस्त्रिशीष्ट कथयति व्याख्याता किं कथयति लुङि परस्मैपदे अस्तार्षि अस्तु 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 आदौ तर्हि वयम् आशीर्लिङि आत्मनेपदपक्षे इटः पक्षरूपाणि वदामः। स्तरिशीष्ट स्तरिशीयास्तां स्तरिशीरन् स्तरिशीष्ठाः स्तरिशीयास्थां स्तरिशीध्वं स्तरिशीय स्तरिशीवहि स्तरिशीमहि। इडभावपक्षे स्त्रिशीष्ट एवं खलु। द्विवचने स्तरिशीया स्त्रिशीष्ट इति अस्ति खलु एकवचने। स्त्रिशीयास्तां स्त्रिशीरन् स्त्रिशीष्ठाः स्त्रिशीयास्थां स्त्रिशीध्वं स्त्रिशीय स्त्रिशीवहि स्त्रिशीमहि इति इमानि रूपाणि भवन्ति। सम्यक्। ततः लुङि अस्तरिष्ट अस्तृता इति रूपद्वयं मूले दृश्यते। व्याख्याता कथयति लुङि परस्मैपदे अस्तार्षीत्। अस्तु आदौ परस्मैपदे कथयामः। अस्तार्षीत् अस्तार्ष्टाम् अस्तार्षुः अस्तार्षीः अस्तार्ष्टम् अस्तार्ष्ट अस्तार्षम् अस्तार्ष्व अस्तार्ष्मा इति इमानि रूपाणि भवन्ति। सम्यक्। लुङि आत्मनेपदे इटः पक्षे अस्तरिष्ट अस्तरिषातां मूले प्रथमं रूपं किं दत्तमस्ति? आम् तत्र अस्तरिष्ट इत्येव दत्तम्। इटः पक्षे एव दत्तमस्ति। अस्तरिष्ट अस्तरिषाताम् अस्तरिषत अस्तरिष्ठाः अस्तरिषाथाम् अस्तरिध्वम् अस्तरिध्वम् अस्तरिषि अस्तृष्वहि अस्तृष्महि इति इमानि रूपाणि भवन्ति। ततः इडभावपक्षे अपि मूले रूपं प्रदत्तं अवलोक्यते अस्तृता। तर्हि इडभावपक्षे कथं रूपाणि? अस्तृता अस्तृषाताम् अस्तृषत अस्तृथाः अस्तृषाथाम् अस्तृध्वम् अस्तृषि अस्तृष्वहि अस्तृष्महि इति इमानि रूपाणि तत्र भवन्ति। सम्यक्। ततः अग्रे तावदेव लृङ्लकारः अस्ति तस्य रूपाणि कथनीयानि। व्याख्याता किमपि अग्रे कथयन्नस्ति वा इति तु द्रष्टव्यम्। लुङस्तङित्वाः अस्तरिष्ट अस्तृत इति ऋतस्य संयोगादेः इति इटपक्षे पुनः इडभावपक्षे तु ह्रस्वादङ्गादिशो लोपः अस्तु। इदानीम् आशीर्लिङः रूपाणि तर्हि कथयामः। आशीर्लिङि परस्मैपदपक्षे अस्तरिष्यत् अस्तरिष्यताम् अस्तरिष्यन् अस्तरिष्यः अस्तरिष्यतम् अस्तरिष्यत अस्तरिष्यम् अस्तरिष्याव अस्तरिष्याम इति इमानि भवन्ति रूपाणि। आत्मनेपदपक्षे अस्तरिष्यत अस्तरिष्येताम् अस्तरिष्यन्त अस्तरिष्यथाः अस्तरिष्येथाम् अस्तरिष्यध्वम् अस्तरिष्ये अस्तरिष्यावहि अस्तरिष्यामहि इति इमानि रूपाणि भवन्ति। समीचीनम्। ततः स्त्रियधातुगतः तु विशेषसम्पन्नः। अग्रिमः धातुः अधुना द्रष्टव्यः। क्रियहिंसायाम् इति अस्ति धातुः। व्याख्याता कथयति क्रियहिंसायां चकर्थेति नाम सः तु लिटि एव विशेषं कथयन्नस्ति। लटः रूपाणि आदौ वदामः। परस्मैपदे श्नुविकरणप्रत्ययः भवति णत्वादिकं द्रष्टव्यं। गुणः श्नोः च कर्तव्यः। कृणोति कृणुतः कृण्वन्ति कृणोषि कृणुथः कृणुथ कृणोमि कृणुवः कृण्वः कृणुमः कृण्मः लोपश्चास्यान्यत्र समोः इति स्मर्तव्यं सर्वत्र अग्रे निमित्तेषु। आत्मनेपदपक्षे कृणुते कृण्वाते कृण्वते मध्यमपुरुषे कृणुषे कृण्वाथे कृणुध्वे
कृण्वे कृण्वहे कृणुवहे कृण्वहे कृणुमहे कृण्महे इति इमानि रूपाणि भवन्ति। लिटि लिटः प्रयोगः अपि द्रष्टव्यः। किं कथयति इति चेत् तत्र मूले तु चकार चकर्थ इति रूपद्वयं दृश्यते। पुनः आत्मनेपदपक्षस्य चक्रे इत्यपि रूपं दृश्यते। अस्तु, व्याख्या किं कथयति? व्याख्या तु चकर्थ इत्यत्र कथयति। कृ भृ कृ सृ भृ भृ इति थल्यपि नित्यम् इणनिषेधः चक्रुव। अस्तु, तर्हि परस्मैपदपक्षे लिटि कथं रूपाणि इति चेत् चकार चक्रतुः चक्रुः चकरिथ चक्रथुः चक्र चकार चकर अणोत्तमो वा चक्रिव चक्रिम। आत्मनेपदपक्षे चक्रे इति मूलरूपं दृश्यते खलु। अतः चक्रे चक्राते चक्रिरे चक्रिषे चक्राते चक्रिढ्वे चक्रे चक्रिवः चक्रिमहे इति इमानि रूपाणि भविष्यन्ति। चकर्थ इति आत्मनेपदे मध्यमपुरुषे दृष्टं खलु। आम्, अस्तु। नित्यमेण निषेधः अर्थात् चकर्थ इत्येव। अस्तु अस्तु। अग्रे क्रियात् इति तु आशीर्लिङ्गः रूपः प्रयोगः मूले दृश्यते, परन्तु मध्ये अन्ये ये लकाराः सन्ति तत्सम्बन्धिनः प्रयोगान् अपि पश्यामः। तत्र लुटि परस्मैपदपक्षे कर्ता कर्तारौ कर्तारः कर्तासि कर्तास्थः कर्तास्थः कर्तास्मि कर्तास्वः कर्तास्मः। आत्मनेपदपक्षे कर्ता कर्तारौ कर्तारः कर्तासे कर्तासाथे कर्ताध्वे कर्ताहे कर्तास्वहे कर्तास्महे एवं खलु। ततः लृटि परस्मैपदपक्षे करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यथः करिष्यथ करिष्यामि करिष्यावः करिष्यामः इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे करिष्यते करिष्येते करिष्यन्ते करिष्यसे करिष्येथे करिष्यध्वे करिष्ये करिष्यावहे करिष्यामहे। ततः लोटि परस्मैपदे कृणुतात् कृणोतु कृणुतां कृण्वन्तु कृणुतात् कृणु कृणुतं कृणुत कृणवानि कृणवाव कृणवाम। आत्मनेपदपक्षे कृणुतां कृण्वातां कृण्वतां कृणुध्वं कृण्वातां क्षन्तव्य कृणुष्व कृण्वातां कृणुध्वं कृणवै कृणवावहै कृणवामहै। लङि परस्मैपदपक्षे अकृणोत् अकृणुताम् अकृण्वन् अकृणोः अकृणुतम् अकृणुत अकृणवम् अकृणुव अकृण्व अकृणुम अकृण्म लोपश्चास्यान्नतृस्यामोः। अस्तु, आत्मनेपदपक्षे अकृणुत अकृण्वाताम् अकृण्वत अकृणुथाः अकृण्वाताम् अकृणुध्वम् अकृण्वि अकृणुवहि अकृण्वहि अकृणुमहि अकृण्महि इति इमानि रूपाणि भवन्ति। सम्यक्। विधिलिङि परस्मैपदपक्षे कृणुयात् कृणुयातां कृणुयुः कृणुयाः कृणुयातं कृणुयात कृणुयां कृणुयाव कृणुयाम। आत्मनेपदपक्षे कृण्वीत कृण्वीयातां कृण्वीरन् कृण्वीथाः कृण्वीयाथां कृण्वीध्वं कृण्वीय कृण्वीवहि कृण्वीमहि। सम्यक्। ततः परस्मैपदपक्षे आशीर्लिङि तत्र विशेषः उच्यमानः अस्ति व्याख्यातः क्रियादिति। आशीर्लिङि रिङ् शैग् लिङ्षु इति रिङ्। अतः क्रियात् क्रियास्तां क्रियासुः क्रियाः क्रियास्तं क्रियास्त क्रियासं क्रियास्व क्रियास्म। सूत्रमिदं पूर्वं पठितमस्ति, अतः ज्ञानीमः।
ततः आत्मनेपदपक्षे कृषीष्ट इति मूलरूपं दत्तमस्ति। व्याख्याता कथयति उश्च उश्च इति कित्वान्नपुणः क्व कृषीष्ट इत्यत्र इति एतस्मिन् विषये कथयति। कृषीष्ट कृषीयास्तां कृषीरन् कृषीष्ठाः कृषीयास्थां कृषीध्वं कृषीय कृषीवहि कृषीमहि एवं खलु इति आत्मनेपदे आशीर्लिङ्गि। अकार्षीत् कथयति सिचिवृद्धिरपरत्वं व्याख्याता कथयति। अकार्षीत् अकार्ष्टाम् अकार्षुः अकार्षीः अकार्ष्टम् अकार्ष्ट अकार्षम् अकार्ष्व अकार्ष्म समीचीनं। ततः आत्मनेपदपक्षे अकृता इति कथयति मूले। व्याख्याता कथयति अकृतेति ह्रस्वादङ्गात् इति सिचो लोपः। अकृता अकृशाताम् अकृशत अकृथाः अकृशाथाम् अकृध्वम् अकृषि अकृष्वहि अकृष्महि समीचीनं। ततः लृङ्लकारः भवति। तस्य परस्मैपदपक्षे अकरिष्यत् अकरिष्यताम् अकरिष्यन् अकरिष्यः अकरिष्यतम् अकरिष्यत वृद्धनः सिये इति स्मर्तव्यम्। अकरिष्यः अकरिष्यम् अकरिष्यत अकरिष्यम् अकरिष्याव अकरिष्याम क्षन्तव्यः। पुनः वदामि परस्मैपदे अकरिष्यत् अकरिष्यताम् अकरिष्यन् अकरिष्यः अकरिष्यतम् अकरिष्यत अकरिष्यम् अकरिष्याव अकरिष्याम लृङि। आत्मनेपदे अकरिष्यत अकरिष्येताम् अकरिष्यन्त अकरिष्यथाः अकरिष्येथाम् अकरिष्यध्वम् अकरिष्ये अकरिष्यावहि अकरिष्यामहि इति इमानि रूपाणि भवन्ति। सम्यक्। इति कृञ इति धातोः विशेषः। डुक्रिञकरणे इति पठिष्यते सः तु भिन्नः। अस्तु, अधुना अग्रे धातुः अस्ति वृञवर्णे इति। सम्यक्। वर्णार्थकः अयं धातुः सकर्मकः एव भवति। व्याख्याता कथयति सेट्। अस्तु, तर्हि प्रकृते लटः रूपाणि वदामः। वृणोति वृणुतः वृण्वन्ति वृणोषि वृणुथः वृणुथ वृणोमि वृण्वः वृण्वः वृणुमः वृण्मः लोपश्चासेनाद्रस्यामोः। अस्तु, लटि आत्मनेपदे वृणुते वृण्वाते वृण्वते खलु। वृणुषे वृण्वाथे वृणुध्वे वृण्वे वृणुवहे वृण्वहे वृणुमहे वृण्महे इति इमानि रूपाणि भवन्ति। लिटि केचन विशेषाः उच्यमानाः सन्ति। कथयति व्याख्यातादौ कथयति ववार वव्रुः। नाम ववार इति प्रथमपुरुषस्य एकवचने परस्मैपदपक्षे, ततः वव्रतुः इति द्विवचने, बहुवचने वव्रुः इति प्रथमपुरुषः। मध्यमपुरुषे केचन विशेषाः उच्यमानाः सन्ति। तदर्थं सूत्रम् अग्रिमम् अस्माभिः पठनीयं वर्तते। सूत्रं वर्तते एवं बभूता ततन्थजगृम्भववर्थेति निगमे इत्यस्ति सूत्रं। सम्यक्। किमिदं कथयति सूत्रं तदस्ति द्रष्टव्यं। सूत्रे तत्र बभूथा ततन्थजगृम्भववर्थ इति एकं पदं वर्तते। निगमे इति अपरं पदं सप्तम्यन्तं वर्तते। प्रथमं पदं कीदृशमस्ति इति द्रष्टव्यमस्ति। तत्र बभूथश्च आततन्थश्च
जगृम्भश्च ववर्थश्च। हाँ, बभूतात् तन्थ जगृम्भववर्थेति इति एकं पदमस्ति वस्तुतः। बभूतात् तन्थ जगृम्भववर्थाः इति एते, नाम इति एतेन शब्देन अत्र समासः वर्तते। मयूरव्यंसकादित्वात् वा अथवा कथञ्चित् समासः वक्तव्यः। समस्तपदं चेत् इति पदम् अत्र अन्ते अव्ययीभूतमस्ति, अतः अव्ययत्वम् अस्य समग्रस्य पदस्य स्वीकर्तुं शक्यते। अथवा बभूथा ततन्थ जगृम्भववर्थ इति विभक्तिकः निर्देशः द्रष्टव्यः। इति अव्ययं निगमेति सप्तम्यन्तम् इति वा अत्र अस्माभिः विशेषः ग्राह्यः। व्याख्याता कथयति निगमो वेदः, वेदस्य अपरं नाम निगमः इत्यपि भवति। तदाह येषां वेद इति मूले सूत्रार्थः द्रष्टव्यः। किमुच्यते? येषां केषां ये अत्र निपातिताः सन्ति, एवं खलु। येषां नाम बभूथादयः, येषां वेदे इडभावः निपात्यते इत्युच्यते, एवं खलु। तदाह येषां वेदे। व्याख्याता कथयति ननु कृसृवृभृ इति निषेधादेव थलि ववर्थ इति सिद्धे किमर्थं ववर्थग्रहणम् इति आह तेन भाषायां थलीडिति मूले पश्यन्। वेदे खलु निपात्यते, अत्र कुतः पठनीयं चेत् तेन भाषायां थलि इट् नाम वृ धातोः भाषायां थलि इडागमः भवत्येव। वेदे तत्र अनिट्त्वं निपात्यते चेत् तच्च यद्यपि न कृवृभृ इत्यादिना एव सिद्ध्यति, न कृसृभृभृ इति, तथापि अत्र निपातनं ज्ञापयति यत् भाषायाम् इट् भवत्येव इति भावः। सम्यक्। तदेव अग्रे व्याख्याति निगमे एव वृणोतेः थलि इण्निषेधः इति नियमलाभात् इति भावः। अतः ववरिथा इति रूपं कथयति। मध्यमपुरुषस्य एकवचने ववरिथा इति प्रयोगः भवति। सम्यक्। ववरिथा वव्रथुः वव्र ववार ववर ववृव ववृम इति इमानि रूपाणि परस्मैपदपक्षे भवन्ति। आत्मनेपदरूपाणि वव्रे वव्रिवहे इति रूपद्वयं मूले दत्तमस्ति। व्याख्याता कथयति वव्रे वव्राते, प्रथमपुरुषे कथं रूपाणि? वव्रे वव्राते वव्रिरे ववृषे, मूले ववृव इति दत्तमस्ति खलु अत्र। अस्तु तत्तु परस्मैपदपक्षे। अस्तु। तर्हि आत्मनेपदपक्षे प्रथमपुरुषे वव्रे वव्राते वव्रिवहे वव्रिरे, मध्यमपुरुषे वव्रिषे वव्राथे वव्रिड्भे वव्रे वव्रिवहे वव्रिमहे इति इमानि रूपाणि भवन्ति। व्याख्याता कथयति वव्रिषे ब्रूतो वा इति मत्वा आह। आम्। लुडादिषु तत्र विकल्पः द्रष्टव्यः। कस्य? इटः। अतः लुटि इटः पक्षे नैव, इटः दीर्घविकल्पः। अतः ह्रस्वपक्षे तु वरिता वरितारो वरितारः वरितासि वरितास्तः वरितास्थ वरितास्मि वरितास्वः वरितास्मः। तत्रापि आत्मनेपदपक्षे वरिता वरितारो वरितारः वरितासे वरितासाथे वरिताद्भे वरिताहे वरितास्वे वरितास्महे। इदानीम् इटः दीर्घपक्षे अपि द्विविधानि रूपाणि परस्मैपदे। वरीता वरीतारो वरीतारः वरीतासे वरीतासि वरीतास्थः वरीतास्थः वरीतासे वरीतास्मि वरीतास्वः वरीतास्मः। आत्मनेपदपक्षे वरीता वरीतारो वरीतारः वरीतासे वरीतासाथे वरीताद्भे वरीताहे वरीतास्वहे वरीतास्महे इति इमानि रूपाणि भवन्ति। अग्रे आशीर्लिङ्गे कश्चन विशेषः वक्ष्यते, परन्तु नाम सूत्रम् एकं वक्ष्यते, परन्तु ततः पूर्वम् आशीर्लिङ्गः प्राक्
यानि रूपाणि सम्भवन्ति तानि रूपाणि अत्र वदामः। अस्तु, लुटः अनन्तरं कः लकारः? लृट्लकारः। सम्यक्। परस्मैपदे तत्रापि इटः दीर्घाभावपक्षे वरिष्यति, वरिष्यतः, वरिष्यन्ति, वरिष्यसि, वरिष्यथः, वरिष्यथः, वरिष्यामि, वरिष्यावः, वरिष्यामः। इटः दीर्घपक्षे वरिष्यति, वरिष्यतः, वरिष्यन्ति, वरिष्यसि, वरिष्यथः, वरिष्यथः, वरिष्यामि, वरिष्यावः, वरिष्यामः। आत्मनेपदे इटः ह्रस्वाभावपक्षे वरिष्यते, वरिष्येते, क्षन्तव्य, इटः ह्रस्वपक्षे वरिष्यते, वरिष्येते, वरिष्यन्ते, वरिष्यसे, वरिष्येथे, वरिष्यध्वे, वरिष्ये, वरिष्यावहे, वरिष्यामहे। इटः दीर्घपक्षे वरीष्यते, वरीष्येते, वरीष्यन्ते, वरीष्यसे, वरीष्येथे, वरीष्यध्वे, वरीष्ये, वरीष्यावहे, वरीष्यामहे इति इमानि रूपाणि भवन्ति। सम्यक्। ततः लोटि परस्मैपदपक्षे वृणोतु, वृणुतात्, वृणुतां, वृण्वन्तु, वृणुवृणुतात्, वृणुतं, वृणुत, वृणवानि, वृणवाव, वृणवाम। आत्मनेपदपक्षे वृणुतां, वृण्वातां, वृण्वतां, वृणुष्व, वृण्वाथां, वृणुध्वं, वृणवै, वृणवावहै, वृणवामहै इति इमानि रूपाणि भवन्ति। ततः लङि परस्मैपदपक्षे अवृणोत्, अवृणुताम्, अवृण्वन्, अवृणोः, अवृणुतम्, अवृणुत, अवृणवम्, अवृणुव, अवृण्व, अवृणुम, अवृण्म इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे लङि अवृणुत, अवृण्वाताम्, अवृण्वत, अवृणुधाः, अवृण्वाथाम्, अवृणुध्वम्, अवृण्वि, अवृणुवहि, अवृण्वहि, अवृणुमहि, अवृण्महि। लोपश्चास्यानत्रसंयोमोः इति स्मर्तव्यम्। अस्तु। विधिनि परस्मैपदपक्षे वृणुयात्, वृणुयातां, वृणुयुः, वृणुयाः, वृणुयातं, वृणुयात, वृणुयां, वृणुयाव, वृणुयाम। आत्मनेपदपक्षे वृण्वीत, वृण्वीयातां, वृण्वीरं, वृण्वीथाः, वृण्वीयाथां, वृण्वीध्वं, वृण्वीय, वृण्वीवहि, वृण्वीमहि इति इमानि रूपाणि भवन्ति। सम्यक्। ततः अग्रे परस्मैपदपक्षे आशीर्लिङि विशेषः पठनीयः वर्तते। तत्र सूत्रद्वयं युगपत् पठ्यमानं वर्तते, पश्यामः। व्याख्याता कथयति लिङ्सिचोः साप्तमिकं सूत्रद्वयं पठ्यते। लिङ्सिचोरात्मनेपदेषु इत्यस्ति एकं सूत्रं। सम्यक्। तत्र लिङ्सिचोः इति लिङ्च सिच च लिङ्सिचौ एवं किल, तयोः लिङ्सिचोः सप्तमी विभक्तेः द्विवचनं भवति, परसप्तमी भवति। आत्मनेपदेषु सप्तमी विभक्तेः एकवचनं भवति। व्याख्याता कथयति इट्, इट्सनि वा इत्यतः इड् वा इत्यनुवर्तते, वृतो वा इत्यतः वृत् इति तदाह वृङ् वृङ्भ्याम् इत्यादिना सूत्रार्थः द्रष्टव्यः। किं कथयति? वृङ् वृङ्भ्यां रुदन्ताच्च परयोः लिङ्सिचोः इड् वा स्यात् तङि। वृङ् वृङ्भ्यां रुदन्ताच्च परयोः, रुदन्ताच्च लिङ्सिचोः विकल्पेन इड् भवति तङि, तङ् यदा परतः भवति तदा। सम्यक्। अस्तु, अत्र पुनः एकं सूत्रं पठामः आदौ। न लिङि, न इति अव्ययपदं भवति, लिङि इति सप्तम्यन्तं भवति। व्याख्याता कथयति वृतो वा इत्यतः वृत् इत्यनुवर्तते, लिङि इति षष्ठ्यर्थे सप्तमी भवति। आर्धधातुकस्य इड्वलादे इत्यतः इडित्यनुवृत्तं षष्ठ्या विवरणम्यते, ग्रहोरिदीर्घः इत्यतः दीर्घ इत्यनुवर्तते, तदाह वृत् इति सूत्रार्थः द्रष्टव्यः मूले।
वृतः लिङ्गः इटः दीर्घः न स्यात् इति। अयम् इटः दीर्घस्य निषेधः। प्राक्तनसूत्रेण तु विकल्पेन इड् विधानं कृतम्, अतः इड् पक्षे एकं रूपं भविष्यति, इडभावपक्षे एकं रूपं भविष्यति, परन्तु इटः दीर्घः, इट् पक्षे इटः दीर्घः न भविष्यति इति भावः। कथयति व्रिङ् व्रिङ्भ्यां ऋकारान्ताच्च इत्यर्थः। वरिशिष्टे इति कथयति इट् पक्षे वृतो वा इति प्राप्तः दीर्घो न भवति इति। अतः कथं रूपाणि? वरिशिष्ट वरिशीयास्तां वरिशीरन्। परन्तु ततः पूर्वं परस्मैपदे पक्षे अपि रूपाणि वक्तव्यानि खलु इति तु आत्मनेपदपक्षे विशेषः उच्यमानः अस्ति। परस्मैपदपक्षे कथं रूपाणि? व्रियात् व्रियास्तां व्रियासु व्रियाः व्रियास्तं व्रियास्त व्रियासं व्रियास्व व्रियास्म। आत्मनेपदपक्षे वृषीष्ट वृषीयास्तां नैव वरिशीष्ट वरिशीयास्तां वरिशीरन् वरिशीष्ठाः वरिशीयास्थां वरिशीध्वं वरिशीय वरिशीवहि वरिशीमहि इति इटः पक्षे। अपि च वृतो वा इत्यस्य निषेधे च सति रूपं। सम्यक्। इडभावपक्षे रूपं वृषीष्ट कथिति व्याख्याता, इडभावपक्षे उश्च इति कित्वान् न गुणः। सम्यक्। अतः वृषीष्ट वृषीयास्तां वृषीरन् वृषीष्ठाः वृषीयास्थां वृषीध्वं वृषीय वृषीवहि वृषीमहि इति इमानि रूपाणि तत्र भवन्ति। लुङि अग्रे रूपाणि द्रष्टव्यानि सन्ति। कथयति अवारीत्, मूले अस्ति खलु अवारीत्। कथयति लुङि परस्मैपदे सिचि वृद्धिः, अवारिष्टाम् अवारिषुः। कथयति सिचि च परस्मैपदेषु इति निषेधात् इह वृतो वा इति न दीर्घः। सम्यक् एवं खलु? कथयति आम् अस्तु, तर्हि कथं रूपाणि? अवारीत् अवारिष्टाम् अवारिषुः अवारीः अवारिष्टम् अवारिष्ट अवारिषम् अवारिष्व अवारिष्म। सम्यक्। लुङि आत्मनेपदे तत्र अवरिष्ट अवरीष्ट इति रूपद्वयं दत्तमस्ति। व्याख्याता कथयति लुङस्तङि सिचि लिङ्सिचोर् आत्मनेपदे इति इट्पक्षे वृतो वा इति दीर्घविकल्पं मत्वा आह अवरिष्ट अवरीष्ट इति। तर्हि दीर्घः भावपक्षे अवरिष्ट, अपि च इटः पक्षे अवरिष्ट अवरिषाताम् अवरिषत अवरिष्ठाः अवरिषाथाम् अवरिध्वम् अवरिषि अवरिष्वहि अवरिष्महि। इटः दीर्घपक्षे अवरीष्ट अवरीषा अवरीषाताम् अवरीषत अवरीष्ठाः अवरीषाथाम् अवरीध्वम् अवरीषि अवरीष्वहि अवरीष्महि। इडभावपक्षे अवृत इति रूपं दत्तम्। अवृत इति कथयति इडभावपक्षे ह्रस्वादङ्गादिशो लोपः। सम्यक्। अवृत अवृता अवृत अवृषाताम् अवृषत अवृथाः अवृषाथाम् अवृध्वम् अवृषि अवृष्वहि अवृष्महि इति इमानि रूपाणि लुङि भवन्ति। लङि क्षन्तव्यं लृङि अपि रूपद्वयं। तत्र वस्तुतः चतुर्विधानि रूपाणि भवन्ति। तत्रापि लृङि परस्मैपदे इटः दीर्घः भावपक्षे अवरिष्यत् अवरिष्यताम् अवरिष्यन् अवरिष्यः अवरिष्यतम् अवरिष्यत अवरिष्यम् अवरिष्याव अवरिष्याम। इटः दीर्घपक्षे वृतो वा अवरीष्यत अवरीष्यताम् अवरीष्यन् अवरीष्यः अवरीष्यतम् अवरीष्यत अवरीष्यम् अवरीष्याव अवरीष्याम। सम्यक्। आत्मनेपदे इटः ह्रस्वपक्षे अवरिष्यत अवरिष्येताम् अवरिष्यन्त अवरिष्यथाः अवरिष्येथाम् अवरिष्यध्वम् अवरिष्ये अवरिष्यावहि अवरिष्यामहि। दीर्घपक्षे अवरीष्यत अवरीष्येताम् अवरीष्यन्त अवरीष्यथाः अवरीष्येथाम् अवरीष्यध्वम् अवरीष्ये अवरीष्यावहि अवरीष्यामहि इति इमानि रूपाणि तत्र भवन्ति। सम्यक्। ततः अग्रे रूपं भवति, नैव वृञधातोः रूपाणि सम्पन्नानि। अग्रे धातुः भवति धुञ्यकम्पने, प्रायः आम्
अत्र विद्यमानेषु ञित्सु अयम् अन्तिमः अधुना पठ्यमानः वर्तते। धुञ्कम्पने लटः रूपद्वयं दत्तं, धुनोति धुनुते, ततः साक्षात् लुङः चर्चा क्रियमाणा अस्ति व्याख्यात्र। नैव मूले व्याख्याता कथयति धुञ्कम्पने ह्रस्वान्तो इमनिट् श्वुञ इव रूपाणि। सम्यक्। अस्तु, तर्हि धुनोति धुनुतः धुन्वन्ति, धुनोषि धुनुथः धुनुथः, धुनोमि धुन्वः धुन्वः धुनुमः धुन्मः, लोपश्चास्यानत्रस्यामो इति स्मर्तव्यम्। अस्तु, लटि आत्मनेपदे धुनुते धुन्वाते धुन्वते, धुनुषे धुन्वाथे धुनुध्वे, धुन्वे धुनुवहे धुन्वहे धुनुमहे धुन्महे इति इमानि रूपाणि भवन्ति। ततः लिटि परस्मैपदे दुधाव दुधुवतुः दुधुः, दुधुवित दुधोत दुधुवतुः दुधुव, दुधाव दुधव दुधुविव दुधुविम। आत्मनेपदपक्षे दुधुवे दुधुवाते दुधुविरे, दुधुविषे दुधुवाथे दुधुविध्वे, दुधुवे दुधुविवहे दुधुविमहे। लुटि परस्मैपदपक्षे धोता धोतारौ धोतारः, सकर्मकः अयं सकर्मकः प्रायः। धोतासि धोतास्थः धोतास्थः, धोतास्मि धोतास्वः धोतास्मः। आत्मनेपदपक्षे धोता धोतारौ धोतारः, धोतासे धोतासाथे धोताद्वे धोताहे धोतास्वहे धोतास्महे। ततः कर्तरि क्षन्तव्यः, तत्र लुट् सम्पन्नः खलु, एवम्। इदानीं लृट् लकारे परस्मैपदपक्षे धोष्यति धोष्यतः धोष्यन्ति, धोष्यसि धोष्यथः धोष्यथः, धोष्यामि धोष्यावः धोष्यामः। आत्मनेपदपक्षे धोष्यते धोष्येते धोष्यन्ते, धोष्यसे धोष्येथे धोष्यध्वे, धोष्ये धोष्यावहे धोष्यामहे। ततः लोट् लकारः अग्रे भवति, तस्य परस्मैपदपक्षे धृणुतात् नैव धृणोतु नैव धुनोतु, अणत्वाय तु निमित्तं नास्ति एव खलु। धुनोतु धुनुतात् धुनुतां धुन्वन्तु, धुनु धुनुतात् धुनुतं धुनुता, धुनवानि धुनवाव धुनवाम। ततः लोटि आत्मनेपदपक्षे धुनुतां धुन्वातां धुन्वतां, धुनुष्व धुन्वाथां धुनुध्वं, धुनवै धुनवावहै धुनवामहै। सम्यक्। लङि परस्मैपदपक्षे अधुनोत् अधुनाताम् अधुन्वन्, अधुनोः अधुनुतम् अधुनुत, अधुनुवम् अधुनवम् अधुन्व अधुन्व अधुनुम अधुन्म इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे अधुनुता अधुन्वाताम् अधुन्वत, अधुनुथाः अधुन्वाथाम् अधुनुध्वम्, अधुन्वि अधुनुवहि अधुन्वहि अधुनुमहि अधुन्महि इति च इमानि रूपाणि भवन्ति। ततः विधिनिङ्लकारे परस्मैपदे धुनुयात् धुनुयातां धुनुयुः, धुनुयाः धुनुयातं धुनुयात, धुनुयां धुनुयाव धुनुयाम। आत्मनेपदपक्षे धुन्वीत धुन्वीयातां धुन्वीरन् धुन्वीथाः धुन्वीयातां धुन्वीयाथां धुन्वीध्वं धुन्वीय धुन्वीवहि धुन्वीमहि। आशीलिङ्गि परस्मैपदपक्षे धूयात् अकृसावधातुकयोर्दीर्घः इति स्मर्तव्यम्। धूयात् धूयास्तां धूयासुः, धूयाः धूयास्तं धूयास्त, धूयासं धूयासु धूयास्म। ततः आत्मनेपदपक्षे धोषिष्ठ धोषीयास्तां धोषीरन् धोषिष्ठाः धोषीयास्तां धोषीढ्वं धोषीय धोषीवहि धोषीमहि। लुङः मूले रूपं दृश्यते अधौषीत् इति परस्मैपदपक्षे। सम्यक्। अधौषीत् अधौष्टाम् अधौषुः, अधौषीः अधौष्टम् अधौष्ट, अधौषम् अधौष्व अधौष्म। आत्मनेपदपक्षे अधोष्ट अधोषाताम् अधोषत, अधोष्ठाः अधोषाथाम् अधोढ्वम्,
अधोषि अधोष्वहि अधोष्महि। सम्यक्। लृङि परस्मैपदपक्षे अधोष्यत् अधोष्यताम् अधोष्यन्, अधोष्यः अधोष्यतम् अधोष्यत, अधोष्यम् अधोष्याव अधोष्याम। आत्मनेपदपक्षे अधोष्यता अधोष्येताम् अधोष्यन्त, अधोष्यथाः अधोष्येथाम् अधोष्यध्वम् अधोष्ये अधोष्यावहि अधोष्यामहि। सम्यक्। दीर्घान्तोऽप्ययम् इत्यादि व्याख्याता कथ्यते। मूले उक्तं खलु दीर्घान्तोऽप्ययं धूनोति धूनुते। स्वरति सूति धून्यूदितो वा धून्य इति तत्र दीर्घत्वेन पाठः दृश्यते खलु। अतः अयं दीर्घान्तो भवति, सूत्रेपि दीर्घान्तत्वेन निर्देशः अस्ति इति भावः। एवं खलु। कथयति तत्र आदौ लटीरूपाणि वदामः। परस्मैपदपक्षे धुनोति धूनोति धूनुतः धून्वन्ति, धूनोषि धूनुथः धूनुथ, धूनोमि धूनुवः धून्वः धूनुमः धून्मः। आत्मनेपदपक्षे धूनुते धून्वाते धून्वते, धूनुषे धून्वाथे धूनुध्वे, धून्वे धूनुवहे धून्वहे धूनुमहे धून्महे इति इमानि रूपाणि भवन्ति। सम्यक्। ततः लिटि परस्मैपदे तत्र नैव आत्मनेपदे रूपाणि उक्तानि खलु मया, धूनुते धुन्वाते धुन्वते एवमेव। अधुना लिट् लकारः भवति। तत्र व्याख्याता किं कथयति पश्यामः। स्वरति सूति धून्योदितो वा इति वेट् दुधविव दुधोद दुधविथ दुधोथ इति रूपद्वयं। प्रथमपुरुषे कथं दुधाव दुधुवतुः दुधुः दुधविथ दुधोथ दुधुवथुः दुधुव कथयति। कितिलिटि शुकः कितिति निषेधं बाधित्वा क्रादिनियमान् नित्यमिट् दुधुविव उत्तमपुरुषे दुधव दुधाव द्विवचने दुधुविव दुधुविम कथयति। स्तूसु धूमिभ्यः परस्मैपदेषु इति नित्यमिट् अधावीत् अधविष्ट अधोष्ट इति तत्र अग्रे लुङः च रूपं तत्र कथयन्नस्ति। भवतु नाम इदानीं सर्वाणि रूपाणि क्रमशः कथयामः। लिटः आत्मनेपदपक्षे दुधुवे दुधुवाते दुधुविरे दुधुविषे दुधुवाथे दुधुविड्भे दुधुविद्भे दुधुवे दुधुविवहे दुधुविमहे विभाषेटः इति स्मर्तव्यम्। लुटि परस्मैपदे अत्र तु वेट्कत्वं भविष्यति। अतः इटः पक्षे धविता धवितारौ धवितारः धवितासि धवितास्तः धवितास्थ धवितास्मिन् धवितास्व धवितास्मः। तदभावपक्षे धोता धोतारौ धोतारः धोतासि धोतास्थः धोतास्थ धोतास्मिन् धोतास्व धोतास्मः। आत्मनेपदपक्षे धविता धवितारौ धवितारः धवितासे धवितासाथे धविताद्वहे धविताहे धवितास्वहे धवितास्महे। इडभावपक्षे धोता धोतारौ धोतारः धोतासे धोतासाथे धोताद्वहे धोताहे धोतास्वहे धोतास्महे इति इमानि रूपाणि भवन्ति। ततः लृटि परस्मैपदे तदेव अत्रापि स्वरति सूति सूयति धून्योदितो इत्यनेन वेट्कत्वम्। इटः पक्षे धविष्यति धविष्यतः धविष्यन्ति धविष्यति धविष्यतः धविष्यतः धविष्यामि धविष्यावः धविष्यामः। सम्यक्। आम्। इडभावपक्षे धोष्यति धोष्यतः धोष्यन्ति धोष्यति धोष्यतः धोष्यतः धोष्यामि धोष्यावः धोष्यामः। लृटि इटः पक्षे परस्मैपदे क्षम्यताम् आत्मनेपदे अधुना खलु। अतः इटः पक्षे धविष्यते धविष्येते धविष्यन्ते धविष्यसे धविष्येते धविष्यद्वहे धविष्ये धविष्ये धविष्यावहे। इटः पक्षे धोष्यते धोष्येते धोष्यन्ते धोष्यसे धोष्येते धोष्यद्वहे धोष्ये धोष्यावहे धोष्यामहे। सम्यक्। लोटि परस्मैपदपक्षे धूनोतु धुनुतात् धूनुतां धुन्वन्तु धूनु धूनुतात् धूनुतं धूनुत धूनवानि धूनवाव धूनवाम। आत्मनेपदपक्षे धूनुतां धून्वातां धून्वतां धूनुष्व धून्वाथां धूनुद्धं धूनवै धूनवावहि धूनवामहि इति
लोटि रूपाणि भवन्ति। लङि परस्मैपदपक्षे अधुनोत् अधुनाताम् अधुनोत् अधुनुताम् अधून्वन् नैव पुनः वदामि अधुनोत् अधूनुताम् अधून्वन् अधूनोः अधूनतम् अधूनत अधूनवम् अधूनुव अधून्व अधूनुम अधून्म इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे अधूनुत अधून्वाताम् अधून्वत अधूनुथाः अधून्वाथाम् अधून्वध्वम् अधून्वि अधून्वहि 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 अधून्महि अधून्महि इति इमानि रूपाणि भवन्ति खलु। इति लङ्लकारः। विधिलिङ्लकारे परस्मैपदपक्षे धूनुयात् धूनुयातां धूनुयुः धूनुयाः धूनुयातं धूनुयात धूनुयां धूनुयाव धूनुयाम। आत्मनेपदपक्षे धून्वित धून्वीयातां धून्वीनं धून्वीथाः धून्वीयाथां धून्वीध्वं धून्वीय धून्वीवहि धून्वीमहि। आशीलिङ्गि परस्मैपदपक्षे धूयात् धूयास्तां धूयासुः धूयाः धूयास्तं धूयास्त धूयासं धूयास्व धूयास्म। आत्मनेपदपक्षे इटः पक्षे धविशीष्ट धविषीयास्तां धविषीरन् धविशीष्ठाः धविषीयास्तां धविषीध्वं धविषीय धविषीवहि धविषीमहि। इडभावपक्षे धोषीष्ट धोषीयास्तां धोषीरन् धोषीष्ठाः धोषीयास्तां धोषीध्वं धोषीष्ठा धोषीय धोषीवहि धोषीमहि इति इमानि रूपाणि भवन्ति। लुङः परस्मैपदे तत्र रूपद्वयं दृश्यते खलु। अधावीत् अधविष्ट मूले अतः अधावीत् इति वृद्धिपक्षे वृद्धिः च भवति खलु इट् च। अतः अधावीत् अधाविष्टाम् अधाविषुः अधावीः अधाविष्टम् अधाविष्ट अधाविषम् अधाविश्व अधाविष्म। सम्यक्। पक्षे अधविष्ट अधविषाताम् अधविषत अधविष्ठाः अधविषाथाम् अधविड्वम् अधविषि अधविश्वहि अधविष्महि इति तु परस्मैपदपक्षे रूपाणि। आत्मनेपदपक्षे नैव क्षन्तव्यः। अधावीत् इत्यादीनि रूपाणि तु परस्मैपदपक्षे खलु। कथम्? अधावीत् अधाविष्टाम् अधाविषुः अधावीः अधाविष्टम् अधाविष्ट अधाविषम् अधाविश्व अधाविष्म। सम्यक्। आत्मनेपदपक्षे तत्र वेट्कत्वेन रूपं दर्श्यते। इटः पक्षे दर्श्यते आदौ अधविष्ट मूले अधविष्ट अधविषाताम् अधविषत अधविष्ठाः अधविषाथाम् अधविड्वम् अधविषि अधविश्वहि अधविष्महि। इडभावपक्षे अधोष्ट अधोषाताम् अधोषत अधोष्ठाः अधोषाथाम् अधोड्वम् अधोषि अधोष्वहि अधोष्महि। लङि परस्मैपदे अधविष्यत् अधविष्यताम् अधविष्यन् अधविष्यः अधविष्यतम् अधविष्यत अधविष्यम् अधविष्याव अधविष्याम। लृङ् लकारे एवं खलु। इडभावपक्षे अधोष्यत् अधोष्यताम् अधोष्यत अधोष्यम् अधोष्यः अधोष्यतम् अधोष्यत अधोष्यम् अधोष्याव अधोष्यामि इति परस्मैपदपक्षे रूपाणि। इदानीं लृङि आत्मनेपदे तत्रापि इटः पक्षे अधविष्यत अधविष्येताम् अधविष्यन्त अधविष्यथाः अधविष्येथाम् अधविष्यध्वम् अधविष्ये अधविष्यावहि अधविष्यामहि। इडभावपक्षे अधोष्यत अधोष्येताम् अधोष्यन्त अधोष्यथाः अधोष्येथाम् अधोष्यध्वम् अधोष्ये अधोष्यावहि अधोष्यामहि इति मतभेदेन प्रकृते रूपाणि भवन्ति। समीचीनम्। एवञ्च तत्र गणारम्भात् नाम शून्य अभिषवे इति धातोः आरभ्य धूयकम्पने अथवा धूयकम्पने नाम अयं दीर्घान्तोऽपि भवति इति मतञ्च पुरस्कृत्य तत्र अनवरतं निरन्तरं ञितः धातवः पठिताः। इदानीम् अग्रे परस्मैपदिनः धातवः पठिष्यन्ते। ते अग्रिमे पाठे अस्माभिः पठिष्यन्ते। अद्यतनपाठः तावत् अत्रैव उपसंहृतिं प्रति नीयते। मङ्गलम्। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवं तौष्टुयमानोऽप्यगुणो विभुर्विजयते दराम्। एवं खलु।
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते स्वादिप्रकरणस्य अस्य द्वितीयः एष पाठः अस्माकं क्रमे सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। स्वादिप्रकरणे क्षन्तव्यः।